श्री गुरुभ्यो नमः हरिः ओम। श्रीमद् भागवतम कैंटो 9 लिबरेशन चैप्टर 18 किंग ययाति रिगेन्स हिज यूथ। शुक उवाच यतिर्ययाति संयातिर् आयतिर्वियति कृतिः षट् इमे नहुषस्यासन् इन्द्रियाणि वदेहिनः राज्यं नैचत्यति पित्रा दत्तं तत्परिणामवित् यत्र प्रविष्टपुरुष आत्मानं नावबुध्यते पितरिभ्रंशिते स्थानाद् इन्द्राण्यादर्शनाद् विजयैः प्रापिते जगरत्वं वै ययातिरभवन् नृपः क्षतश्रुष्पादिषद्दिक्षु भ्रातॄन्भ्राताय वीयसः कृतधारो जुगोपोर्वीं काव्यस्य वृषपर्वणः। श्रीराजोवाच ब्रह्मर्षिर्भगवान् काव्यः क्षत्रबन्धुश्च नाहुषः राजन्यविप्रयोकस्माद् विवाह प्रतिलोमकः। श्रीशुक उवाच एकदा दानवेन्द्रस्य शर्मिष्ठा नाम कन्यका सखी सहस्र संयुक्ता गुरुपुत्र्या च वामिनी देवयान्या पुरोद्याने पुष्पितद्रुम संकुले व्यचरत्खल गीताली नलिनी पुलिने बला था जलाशयमासाद्य कन्या कमललोचनाः धीरेण्यस्य दुकूलानि विजहृसिञ्चतीर्मितः भीक्ष्य व्रजन्तं गिरिशम् सह देव्या वृषस्थितम् सहसोद्धीर्यवासांसि पर्यधुर्व्रीडिता स्त्रियः शर्मिष्ठा जानती वासो गुरुपुत्र्या समव्ययत् स्वीयं मत्वा प्रकुपिता देवयानीदमब्रवीत् अहो निरीक्ष्यताम् अस्य धास्या कर्म ह्य साम्प्रतम् अस्मद्धार्यं द्रुतवती शुनीपहविरद्वरे यैरिदं तपसा सृष्टं मुखं पुंसपरस्य ये धार्यते यैरिह ज्योतिः शिवपन्ता प्रदर्शितः यान् पन्तन्त्युपतिष्ठन्ते लोकनाथा सुरेश्वराः भगवान् अपि विश्वात्मा पावनश्रीनिकेतनः वयं तत्रापि भृगवः शिष्योऽस्यान पिता सुरः अस्मद्धार्यं द्रुतवती शूद्रो वेदम् इवासति एवं क्षिपन्तीं शर्मिष्ठा गुरुपुत्रीम् अभाषत रुषाश्वसन्त्युरङ्घीव दर्शिता दष्टदच्छदा आत्मवृत्तम् अभिज्ञाय कत्तसे बहुभिक्षुकी किं न प्रतीक्षसे स्माकम् गृहान् बलिभुजो यता एवं विधैः सुपरुषैः
क्षिप्त्वाचार्य सुतां सतीं शर्मिष्ठा प्राक्षिपत् कूपे वासश्चादाय मन्युना तस्यां गतायां स्वगृहं ययातिर्मृगयां चरन् प्राप्तो यद्रुच्चया कूपे जलार्तीतां ददर्शः दत्त्वा स्वं उत्तरं वासस् तस्यै राजा विवाससे गृहीत्वा पाणिना पाणिम् उज्जहारदया परः तं वीरम् आहौशनसी प्रेम निर्भरया गिरा राजंस्त्वया गृहीतो मे पाणिपरपुरञ्जय हस्तग्राहो परो मा भूद् गृहीतायास्त्वया हि मे येष ईष कृतो वीर सम्बन्धो नौ न पौरुषः यदिदं कूपमग्नाय भवतो दर्शनं मम न ब्राह्मणो मे बबिता हस्तग्राहो महाभुज खचस्य बार्हस्पत्यस्य शापाद्यम् अशपं पुरा ययातिरनभिप्रेतं दैवोपहृतमात्मनः मनस्तु तद्धतं बुद्ध्वा प्रतिजग्राह तद्वचः घते राजनिसाधीरे तत्र स्म रुदती पितुः न्यभेदयत्ततः सर्वम् उक्तं शर्मिष्ठया कृतम् धुर्मना भगवान् काव्यः पौरोहित्यं विगर्हयन् स्तुवन् वृत्तिं च कापोतीं दुहित्रासययौ पुरात् वृषपर्पातमाज्ञाय प्रत्यनीकविवक्षितम् घुरुं प्रसादयन्मूर्ध्ना पादयोपतितपति क्षणार्दमन्युर्भगवान् शिष्यं व्याचष्ट भार्गवः खामोऽस्याक्रियतां राजन् नैनां त्यक्तुम् इहोत्सहे ठतेत्यवस्थिते प्राह देवयानी मनोगतम् पित्रा दत्तायतो यास्ये सानुगायातु माम् अनु पित्रा दत्ता देवयान्यै शर्मिष्ठा सानुगा तदा स्वानां तत्सङ्कटं वीक्ष्य तदर्थस्य च गौरवम् देवयानीं पर्यचरत् स्त्रीसहस्रेण दासवत् नाहुषाय सुतां दत्त्वा सह शर्मिष्ठयोशना तमाह राजन् चर्मिष्ठाम् आदास्तल्पेन कर्हिचित् विलोक्यौशनसीं राजन् चर्मिष्ठा सुप्रजां क्वचित् तं ये बब्रे रहसि सख्यापतिं मृतौ सती राजपुत्र्यार्दितोपत्ये धर्मं चावेक्ष्य धर्मवित् स्मरन् शुक्रवचःकाले दृष्टं येवाप्यपद्यत यदुं चतुर्वसुं चैव देवयानी व्यजायत त्रुह्युं चानुं च पूरुं च शर्मिष्ठा वार्षपर्वणि गर्भसम्भवमासूर्या भर्तुर्विज्ञायमानिनि देवयानी पितुर्गेहम् ययौ क्रोधविमूर्छिता प्रियाम् अनुगतकामी वचोभिरुपमन्त्रयन् न प्रसाधयितुं शेके पादसंवाहनादिभिः शुक्रस्तमाह कुपितः स्त्रीकामानृतपूरुष
वाम जरा विषदां मंद विरूपकरणी नृणां श्रीजयातिर उवाच अतृप्तोऽस्म्यद्य कामानां ब्रह्मं दुहितरिस्मते यतस्यतां यता कामं वयसा योऽभिधास्यति इति लब्धव्यवस्थानः पुत्रं ज्येष्ठम् अवोचत यदो तात प्रतीच्येमां जरां देहि निजं वयः माता महकृतां वत्स न तृप्तो विषयेष्वहं वयसा भवदीयेन रंस्ये कतिपया समाः श्रीयधुर् उवाच नोत्सहे जरसास्तातुम् अन्तरा प्राप्तया तव अविदित्वा सुखं ग्राम्यं वैतृष्ण्यं नैति पूरुषः धुर्वसुश्चोदितपित्रा द्रोह्युश्चानुश्च भारत प्रत्याचक्युरधर्मज्ञा ह्यनित्ये नित्यबुद्धयः अपृच्छत्तनयं पूर्वं वयसोनं गुणादिकं न त्वम् अग्रजवद्वत्स मां प्रत्याख्यातुमर्हसि श्रीपूरुर्उवाच खोनु लोके मनुष्येन्द्र पितुरात्मकृतपुमान् प्रतिकर्तुं क्षमो यस्य प्रसादाद्विन्दते परम् उत्तमश्चिन्तितं कुर्यात् प्रोक्तकारी तु मध्यमः अदमो श्रद्धया कुर्यात् अकर्तोच्चरितं पितुः इति प्रमुदितः पूरुः प्रत्यगृह्णाज्जरां पितुः सोऽपि तद्वयसा कामान् यतावज्जुजुषे नृप सप्तद्वीपपतिः सम्यक् पितृपत्पालयन् प्रजाः यतोपघोषं विषयान् जुजुषे व्याहतेन्द्रियः देवयान् यप्यनुदिनं मनोवाग्देहवस्तुभिः प्रेयसः परमां प्रीतिम् उवाह प्रेयसीरहः अयजद्यज्ञपुरुषं क्रतुभिर्भूरि दक्षिणैः सर्वदेवमयं देवं सर्ववेदमयं हरिं यस्मिन् इदं विरचितं व्योम्नीव जलधावलिः नानेव भाति ना भाति स्वप्नमाया मनोरथः थमेव हृदि विन्यस्य वासुदेवं गुहाशयं नारायणम् अनीयांसं निराशीर्अयजत्प्रभुम् एवं वर्षसहस्राणि मनःषष्टैर्मनःसुखम् विददानोऽपि नातृप्यत् सार्वभौमकधीन्द्रियैः